कनकदासस्य कवित्वम्। कोसलराज्ये कनकदासः नाम कृषिकः आसीत्। सः बहु उत्तमः आसीत्। स्वस्य लघुक्षेत्रे कृषिं कुर्वन् सन्तोषेण सरलजीवनं कुर्वन् आसीत् सः। एकदा कनकदासस्य ग्रामं प्रति विष्णुशर्मा नाम कश्चित् कविः आगतवान्। तस्य काव्यं श्रोतुं ग्रामस्थाः सर्वे राममन्दिरम् आगतवन्तः। विष्णुशर्मा स्वकविताः श्रावितवान्। तस्य कविताः सरलाः, उन्नतभावयुक्ताः, सुलभग्राह्याः च आसन्। अतः ताः श्रुत्वा सर्वे श्लाघनपूर्वकं करताडनं कृतवन्तः। केचन हारसमर्पणं कृतवन्तः, पुनः केचन धनदानद्वारा स्वस्य अभिमानं प्रदर्शितवन्तः। विष्णुशर्मा कृतज्ञताः समर्पयन् कवित्वं पुरस्कृता राज्ञा दत्तं सुवर्णपदकं, ग्रामप्रमुखेण दत्तं सुवर्णं च दर्शितवान्। विश्वशर्मणः कविताः श्रोतुम् आगतवत्सु कनकदासः अपि अन्यतमः। सः ग्रामजनैः कृतं कवेः सम्मानं दृष्ट्वा नितराम् आश्चर्यचकितः जातः। तस्यां रात्रौ निद्रा अपि न आगता तस्य। ग्रामस्थाः किमर्थं तस्य तादृशं सम्माननं कृतवन्तः इति चिन्तनम् आरब्धवान् सः। जनानां मनसि कवित्वस्य विषये अधिकगौरवादिकम् अस्ति इति ज्ञातवान् कनकदासः। तस्मिन् क्षणे एव स्वयं कविना भूत्वा मया जनानां गौरवं सम्पादनीयम् इति सः निश्चितवान्। यदि तथा कर्तुं शक्नोमि तर्हि मया अपि न केवलं ग्रामप्रमुखतः अपि तु राजतः अपि सुवर्णपदकादीन् प्राप्तुं शक्यते, धनसम्पादनम् अपि कर्तुं शक्यते इति चिन्तितवान् सः। लेखनीं स्वीकृत्य दीपस्य समीपे उपविश्य कविताः लेखितुं प्रयत्नम् आरब्धवान्। परन्तु कं विषयम् अधिकृत्य लेखनीयम् इति न ज्ञातं स्म तेन। एकदा तस्य दृष्टिः घोरिकां कुर्वत्याः सुप्तवत्याः पत्न्याः उपरि अपतत्। अनुक्षणं कनकदासः चिन्तितवान् यत् घोरिकाम् अधिकृत्य एव कविता लेखनीया इति। अतः सः पत्न्याः घोरिकायाः विषये एव कवितां लिखितवान्। लिखितां स्वकवितां पठितवतः तस्य बहु आश्चर्यम् अभवत्। अनन्तरं किञ्चित् कालाभ्यन्तरे एव तेन निद्रा प्राप्ता। स्वप्ने तेन दृष्टं यत् ग्रामस्थाः तं शिबिकायाम् उपवेश्य राज्ञः समीपं नीतवन्तः इति। राजा तेन लिखिताः कविताः श्रुत्वा अत्यन्तं सन्तुष्टः सन् एतस्य पादे कङ्कणं धारितवान् इति च। तस्मिन् दिने प्रातः जागरितः सः स्वप्नं स्मृत्वा बहु सन्तोषम् अनुभूतवान्। स्वकविताः कस्यचित् पुरतः श्रावणीयाः इति इच्छा तस्य मनसि उद्भूता। पार्श्वगृहस्य वेङ्कटेशः एतस्य आत्मीयमित्रम् आसीत्। सः तस्य समीपं गत्वा, वेङ्कटेश, अहं कवितां लिखितवान् अस्मि, भवतः पुरतः पठितुम् आगतवान् अस्मि इति उक्त्वा घोरिकाकवितां पठितवान्। तां कवितां श्रुत्वा वेङ्कटेशः कोपेन, आरात्रि भवतः पत्न्याः घोरिकाकारणतः निद्रा नास्ति अस्माकम्। प्रातः भवतः कविताश्रवणम्, धिक् भवतः सहवासम्। इतः परम् एतादृशीः अर्थहीनकविताः मम पुरतः मा आनयतु इति उक्तवान्। एतत् श्रुत्वा कनकदासः खिन्नः जातः। कवितास्वादेन वेङ्कटेशस्य रुचिः एव नास्ति इति सः चिन्तितवान्। तस्मिन् दिने सायङ्काले तस्य गुरुः रामकृष्णः मार्गे गच्छन् दृष्टः।
कनकदासः तस्य पुरतः स्वकविताः श्रावितवान्। ताः श्रुतवतः रामकृष्णस्य हृदये क्लेशः आरब्धः। सः तस्य कविताः मनसि एव निन्दितवान्, परन्तु प्रत्यक्षं तु किमपि न उक्तवान्, यतः सः कनकदासतः धनं ऋणरूपेण स्वीकृतवान् आसीत्। रामकृष्णः असहजहासं प्रदर्शयन्, कनक, विष्णुशर्मणः कविताः किञ्चित् वा ज्ञायन्ते मया, परन्तु भवतः कवितानाम् एकः शब्दः अपि न अवगम्यते। एतेन ज्ञायते यत् विष्णुशर्मणः कविताः सामान्यस्तरीयाः, भवतः कविताः च उन्नतस्तरीयाः इति। प्रथमं भवान् एताः कविताः ग्रामप्रमुखाय दर्शयतु। विष्णुशर्मणा यथा उपायनं प्राप्तं तथा भवता अपि प्राप्येत इति उक्तवान्। कनकदासः एतानि वचनानि यथार्थानि इति मत्वा ग्रामप्रमुखस्य समीपं गत्वा कविताः श्रावितवान्। ग्रामप्रमुखः विनोदार्थम् एवम् उक्तवान्, कनकदास, एतादृश्यः कविताः मया इतः पूर्वं न श्रुताः एव इति। एवं वदन् सः एकं राङ्कवं 1,000 रजतनाणकानि च दत्त्वा तं प्रेषितवान्। एतेन कनकदासस्य मनसि स्वकाव्यसृष्टिविषये महान् अभिमानः उत्पन्नः। आदिनं कृषिकार्यं परित्यज्य वृषभस्य विषये, कूपविषये, वीथीशुनकविषये च सः कविताः रचितवान्। एताः राज्ञः पुरतः यदि पठिष्यामि तर्हि सः सन्तुष्टः भविष्यति इति मत्वा सः राजधानीं गत्वा राज्ञः दर्शनार्थम् अनुमतिं प्रार्थितवान्। कोसलराज्यस्य राजा काशीपतिः कलारसिकः आसीत्, अपि च काव्यश्रवणे तस्य महती रुचिः आसीत्। कृषिकः अपि कनकदासः कविताः रचितवान् अस्ति इति वार्तां श्रुत्वा सः नितरां सन्तुष्टः। राजसभाप्रवेशार्थं कनकदासाय अनुमतिं दत्तवान् सः। कनकदासः राजसभायां सोत्साहं स्वकविताः श्रावितवान्। ताः श्रुत्वा महाराजस्य शिरोवेदना आरब्धा। सभायाम् उपविष्टाः बहुजनाः स्वकर्णौ हस्ताभ्यां पिहितवन्तौ। महाराजः कनकदासं कोपेन पश्यन्, मूर्ख, एतादृश्यः अशान्तिजनकाः कविताः एतावत्पर्यन्तं मया न श्रुताः एव। एतादृशानि अर्थविहीनकाव्यानि कोऽपि कविताः इति वदति वा इति पृष्टवान्। तदा कनकदासः भयेन कम्पमानः, महाप्रभो, अस्माकं ग्रामस्य गुरुः रामकृष्णः एताः उन्नतस्तरीयाः कविताः इति श्लाघितवान्। ग्रामप्रमुखः अपि इतः पूर्वम् एतादृशी कविता मया न श्रुता इति उक्त्वा राङ्कवं दत्तवान् इति उक्तवान्। तदा महाराजः, एषः कश्चित् उन्मत्तः स्यात्, विचारयन्तु। यदि तथा न, तर्हि एतादृशीः असह्याः अर्थहीनाः कविताः रचिताः यत् तदर्थम् एतस्य शिरच्छेदनं कुर्वन्तु। तावत्पर्यन्तम् एतं कारागारे स्थापयन्तु इति सेवकान् आज्ञापितवान्। सेवकाः कनकदासस्य बन्धनं कृत्वा तस्य गतजीवनं ज्ञातुं तदीयं ग्रामं गतवन्तः। कनकदासस्य कष्टम् अवगतवतः ग्रामप्रमुखस्य बहु खेदः जातः। मया उक्तम् उपहासवाक्यम् एव सत्यम् इति मन्यमानः कनकदासः एतादृशकष्टभाग् जातः। सः कारागारात् मुक्तः भवतु इति चिन्तयन् ग्रामप्रमुखः सेवकान् उक्तवान्, सः एतेषु दिनेषु कविताविषये उन्मत्तः जातः अस्ति, परन्तु उत्तममनुष्यः सः इति। सेवकाः एतं विषयं राजानम् उक्तवन्तः। महाराजः दयादृष्ट्या तं त्यजन्तु इति उक्तवान्।
बन्धनात् मुक्तः कनकदासः इतः परं कदापि कविता न लेखनीया इति निश्चितवान्। ग्रामम् आगतवतः तस्य एकः सप्ताहः अतीतः। तदा कश्चित् अपरिचितः तं द्रष्टुम् आगतवान्। सः कनकदासं दृष्ट्वा महाकविसार्वभौमाय नमः इति वदन् नमस्कृतवान्। तत् श्रुत्वा कम्पमानस्वरेण कनकदासः उक्तवान्, अहं कविसार्वभौमः सर्वथा न। बन्धनात् यदा मुक्तः जातः तदा एव इतः परं कवितां न लिखामि इति निश्चितवान् अस्मि। तत् भवतु, कः भवान् इति पृष्टवान्। तदा सः अपरिचितः हसन्, मम नाम निशाचरः इति। अहं कश्चित् भूतमान्त्रिकः अस्मि। कोसलराजसभायाम् अहं भवतः कविताः श्रुतवान्। भवतः कविताद्वारा धनं सम्पादयितुम् एकम् उपायं चिन्तितवान् अस्मि इति उक्तवान्। एकदा धनाशया गत्वा अहम् अवमानं प्राप्य बद्धः जातः। पुनः कदापि तादृशं दोषं न करिष्यामि इति उक्तवान् कनकदासः। इदानीं तथा न भविष्यति, मयि विश्वासः भवतु इति उक्तवान् निशाचरः। अस्तु, मम कविताः कस्य पुरतः पठनीयाः इति संशयेन एव पृष्टवान् कनकदासः। तावता अन्धकारः व्यापृतः आसीत्। अतः निशाचरः मया सह आगच्छतु इति उक्त्वा कनकदासं श्मशानं प्रति नीतवान्। कनकदासः भयेन सर्वत्र पश्यन्, मया कविताः शवानां पुरतः श्रावणीयाः किम् इति पृष्टवान्। तथा नैव, भवता पिशाचानां पुरतः कविताः श्रावणीयाः। वस्तुतः मनुष्याणां यावती रुचिः भवति ततोपि अधिका रुचिः पिशाचानां भवति कवितानां विषये। इदानीं भवतः कविताः उच्चैः श्रावयतु तावत् इति उक्तवान् निशाचरः। कनकदासः नेत्रे दृढं निमील्य गानम् आरब्धवान्। केषुचित् एव क्षणेषु 10-12 पिशाचाः आगत्य श्रद्धया कविताः शृण्वन्तः मध्ये मध्ये सम्भाषमाणाः स्थितवन्तः। कनकदासः घोरिका शुनकादिविषयान् अधिकृत्य लिखिताः कविताः गीत्वा यदा नेत्रोन्मीलनं कृतवान् तदा परितः सर्वत्र तेन पिशाचाः दृष्टाः। ते सर्वे सन्तोषेण करताडनं कृतवन्तः। केचन पिशाचाः हारान् सृष्ट्वा कनकदासस्य कण्ठे समर्पितवन्तः। अन्ये केचन बृहद्धनस्यूतान् आभरणस्यूतान् च आनीय तस्य पादयोः समीपे स्थापितवन्तः। तस्मात् धैर्यं प्राप्तवान् कनकदासः पुनः एकवारं कविताः गीतवान्। पिशाचाः सन्तृप्त्या शिरः चालयन्तः डयमानाः वृक्षारोहणं कृतवन्तः। कनकदासः धनस्य आभरणानां च स्यूतं यदा सम्यक् स्थापयन् आसीत् तदा निशाचरः आगत्य धनाभरणादिषु मह्यं कस्यचित् भागस्य दानं धर्मसम्मतं खलु इति उक्तवान्। निश्चयेन दीयते इति वदन् कनकदासः सन्तोषेण निशाचराय अर्धभागं दत्त्वा, मम कविताः पिशाचेभ्यः रोचते इति भवान् कथं ज्ञातवान् इति पृष्टवान्। तदा निशाचरः हसन्, मम पिशाचभाषायाः किञ्चित् परिचयः अस्ति। राजसभायाम् अहं यदा भवतः कविताः श्रुतवान् तदा तत्र पिशाचभाषायाः छाया मया अवलोकिता। तदर्थम् एव अहं भवन्तम् अत्र आनीतवान्। मम योजना सफला जाता इति उक्तवान्। स्वकवितायां पिशाचभाषायाः छाया अस्ति इत्येतां वस्तुस्थितिं ज्ञात्वा कनकदासः कवितानिर्माणस्य चिन्तनं सम्पूर्णतया त्यक्तवान्। किन्तु कविताद्वारा धनसम्पादनं करणीयम् इति तदीया आशा तु सफला जाता आसीत्। कथा समाप्ता।